नमः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गे सर्गेऽपि नावजायन्ते प्रलयेन व्यगति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम्। सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय भूतयः सम्भवन्ति याः। तासां ब्रह्ममद्योनिरहं बीजप्रदपिता। सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः। निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम्। सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम्। निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्ते तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाशोपजायते। ज्ञान यदा तदा विद्यात् विवृद्धं सर्वमित्युत। लोभप्रवृत्तिरारम्भः कर्मणामशवस्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। प्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलये याति देहभृत्। तदोत्तमान् लोकान् मलान् प्रतिबध्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते। तदा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणस्तु कृतस्याहुः सात्विकं निर्मलः फलम्। रजसस्तु फलं दुःखम् अज्ञानं तमसं फलम्। सत्त्वा संजायते ज्ञानं रजसो लोभ एव च। प्रमादमोहो तमसो भवतो ज्ञानमेव च। पूर्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः। जगन्नेवृत्तिस्ता अधो गच्छन्ति तामसाः। नान्यं गुणेभ्यः कर्तारे यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। पुराणेतान्तीत्यत्रीन् देहि देहसमुद्भवान्। जन्म मृत्युजरा दुःखे विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गेऽस्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचार कथं चैत्रांसि गुणानतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव। न द्वेष्टि समप्रवृत्तानि न निवृत्तानि काङ्क्षति। उदासीनवदासीनो गुणेर्यो न विचाल्यते। गुणा वर्तन्त इत्येव यो गतिष्ठति नैगते। समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियगीरस्तुल्यनिन्दा न संस्तुतिः। मानापमानयोः तुल्यतुल्यो मित्रारिपक्षयोः। सर्वारम्भ परित्यागी गुणातीतः स उच्यते। माञ्चयो व्यभिचारेण भक्तियोगेन सेवते। सगुणासगीतैतान् ब्रह्म भूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठाममृतस्यावेत्य च। शाश्वतस्य च धर्मस्य सुखदैकान्तिकस्य च। हरिः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। श्रीविचरणार्पितार्पणमस्तु। गोपालकृष्ण भगवान की जय। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमदशाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि हस्तं वेद स वेदवित्। अधश्चोदं प्रवृत्तास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं। यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणि निर्माणमोहाजितसङ्गदोषा
अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्मुक्ताय स्वदुःखसञ्ज्ञैर्गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो इव लोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाभिक्रामतीश्वरः गृहीत्वेतानि संयाति वायुर्गन्धानि भाषयत् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यः स्थितः यतन्तो वेदात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्नस्येच्चाग्नो तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यामोजसा पुष्णामि चौषधीः सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सहस्रजाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनं च वेदे च सर्वैरहमेव वेद्यो वेदान्तकृद्वेददेव चाहं द्वाविमो पुरुषो लोके शरक्षाक्षर एव च शरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्नः परमात्मेति दारुतः यो लोकात्रयमाविश्य विभर्तव्येश्वरः यस्माक्षरमतिलोऽहमक्षरादपि चोत्तमः भगोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत हरि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ओं श्रीकृष्णार्पणमस्तु श्रीगुरुचरणारविन्दार्पणमस्तु बालकृष्ण बालकृष्ण भगवान की जय गोपाल कृष्ण भगवान की जय कन्हैया लाल की जय।